श्रीनारायण हृदय स्तोत्रम्। अस्य श्रीनारायण हृदय स्तोत्रमन्त्रस्य भार्गवऋषिः अनुष्टुप् छन्दः श्रीलक्ष्मीनारायणो देवता। ॐ बीजं नमः शक्तिः नारायणायेति कीलकम्। श्रीलक्ष्मीनारायण प्रीत्यर्थे जपे विनियोगः। करन्यासः ॐ नारायणः परं ज्योतिरिति अंगुष्ठाभ्यां नमः। नारायणः परं ब्रह्मेति तर्जनीभ्यां नमः। नारायणः परो देव इति मध्यमाभ्यां नमः। नारायणः परं धामेति अनामिकाभ्यां नमः। नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः। विश्वन्नारायण इति करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः नारायणः परं ज्योतिरिति हृदयाय नमः। नारायणः परं ब्रह्मेति शिरसे स्वाहा। नारायणः परो देव इति शिखायै वौषट। नारायणः परं धामेति कवचायहम्। नारायणः परो धर्म इति नेत्राभ्यां वौषट। विश्वन्नारायण इति अस्त्राय फट। दिग्बन्धः ॐ ऐन्द्रादिदशदिशम् ॐ नमः। सुदर्शनाय सहस्राराय हुं फट् बध्नामि। नमश्चक्राय स्वाहा इति प्रतिदिशं योज्यम्। अथ ध्यानम्। उद्यादादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिं। त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी। तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरुम्। तत्रस्थं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गं। लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः। नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः। नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः। नारायण परो धर्मो नारायण नमोऽस्तुते। नारायणः परो विद्या विद्या नारायणः परः। विश्वन्नारायणः साक्षान्नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा। वह्निर्नारायणः साक्षान्नारायण नमोऽस्तुते। नारायण उपास्य स्याद्गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम्। सेव्यो नारायणः शुद्धो नारायण नमोऽस्तुते। नारायणस्त्वमेवासि दहराख्ये हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनं।
नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेताञ्च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतम् त्वदन्यन्न हि जानामि पालकं पुण्यवर्धनम् यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहन्नैव सृष्टश्चेन्न स्यात्तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपधृत त्वदन्यः कोऽत्र पापेभ्यस्त्रातास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परम् यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदम् लक्ष्मीहृदयकं स्तोत्रं यदि चेत्तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रोध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेत्यः संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् पुनर्नारायणं जाप्यं संकलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तद्वज्जपादिकं कुर्यादेतत् संकलितं शुभम् सर्वान् कामानवाप्नोति आधिव्याधिभयं हरेत गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकं भूतपैशाचवेतालभयं तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः इत्यथर्वरहस्ये नारायणहृदयं सम्पूर्णम्।